ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः तावत् गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र संज्ञाप्रकरणे स्मः। तत्र चतुर्विंशतितमः पाठः गतः पाठः अस्य प्रकरणस्य प्रवृत्तः। तत्र अस्माभिः ये विषयाः पठिताः ते एवम् आसन्। तत्र विशिष्टा काचित् चर्चा या आरब्धा आसीत्, नाम ह्रस्वः अवर्णः यः भवति सः प्रक्रियादशायां विवृतः, अपि च प्रयोगदशायाम् अथवा प्रयोगे संवृतः भवति। तत् सूत्रकारेण कथं ज्ञाप्यते? तत्र साक्षात् सूत्रमेव पठितम् तेन विवृतं निरूप्य अथवा विवृतस्य संवृतविधानं क्रियते। तच्च संवृतविधानं समग्रायाः अष्टाध्याय्याः दृष्टौ असिद्धं भवति इति कृत्वा सः तत् संवृतविधानं प्रयोगार्थं भवति। उच्चारणसमये अपि मुखात् ह्रस्वस्य अकारस्य विवृतत्वेन उच्चारणं यथा न स्यात् तथा तस्य संवृतत्वं विधीयते। समग्रायाम् अष्टाध्याय्यां विद्यमानः अथवा व्यवह्रियमाणः प्रक्रियात्वेन ह्रस्वः अकारः सः तु विवृतः एव भवति इति एषः विषयः अस्माभिः पूर्वत्र सिद्धम् इति अधिकारपठनद्वारा ज्ञातः। पूर्वत्र सिद्धम् इति अयं कश्चन विशिष्टः अधिकारः पाणिनेः बुद्धिकौशलस्य उत्कृष्टतमं किञ्चन उदाहरणम् अस्माभिः तत्र दृष्टम्। तत्र कश्चन विशिष्टः अर्थः, नाम सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धः भवति, अपि च अधिकारत्वेन यदा अस्य परिगणनं क्रियते तदा अष्टाध्याय्याः आन्तं यावत् अस्य अनुवर्तनं भवति इति कृत्वा सः नियमः अग्रेपि उत्तरोत्तरं, नाम पूर्वत्र सिद्धम् इत्यतः इति सूत्रं यावदपि उत्तरोत्तरं सः नियमः प्रवर्तते एव। अतः त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धं भवति इति काचिद् विशिष्टा व्यवस्था अस्माभिः दृष्टा। तस्य विशिष्टञ्च प्रयोजनं किम् उक्तम् इत्यादि उदाहरणेषु अपि दृष्टम्। इदमपि अस्माकं स्पष्टम् अस्ति यत् त्रिपादी सपादसप्ताध्याय्याः प्रवृत्तौ सत्याम् असिद्धा भवति, अथवा सपादसप्ताध्याय्याः दृष्टौ त्रिपादी असिद्धा भवति। परन्तु त्रिपाद्याः दृष्टौ सपादसप्ताध्यायी अस्ति। एवमेव त्रिपाद्यां विद्यमानं यत् प्रत्येकं सूत्रं वर्तते तस्य दृष्टौ अग्रिमं यत्किमपि नास्ति, परन्तु स्वस्मात् प्राक्तनं तु सर्वम् अपि विद्यते। स्वस्मात् प्राक्तनं तु सर्वमपि सिद्धं वर्तते, परन्तु स्वस्मात् अग्रे विद्यमानं यत्किमपि सिद्धं नास्ति, सर्वम् असिद्धं वर्तते, सर्वम् अविद्यमानं वर्तते इत्यर्थः। एते केचन विशिष्टाः विचाराः अस्माभिः पठिताः। तत्र च शास्त्रातिदेशः एव, नाम शास्त्रासिद्धत्वम् एव अत्र गृह्यते, न तु कार्यासिद्धत्वं गृह्यते इति कस्यचित् विचारस्य बीजम् अस्माकं मनस्सु व्याख्यात्रा उत्पादितं। तस्य च
स्वादिसन्धिप्रकरणे किञ्च शब्दाधिकारप्रकरणे क्रमशः मनोरथशब्दनिरूपणावसरे अपि च शब्दाधिकारप्रकरणे अधःशब्दनिरूपणावसरे तस्य विचारस्य स्पष्टता तत्रैव भविष्यति इति कृत्वा किञ्चन बीजम् अपि अस्माकं मनस्सु उपस्थापितं वर्तते। एतावान् विषयः अस्माभिः गते पाठे चतुर्विंशे पाठे पठितः। इह तावत् पञ्चविंशः पाठः संज्ञाप्रकरणस्य आरब्धः भवति। तत्र व्याख्यातारम् अनुसरन्तः वयम् अग्रिमं विषयं प्रविशामः। अन्तिमा पङ्क्तिः अस्माभिः पठिता आसीत् व्याख्यायाः। विवृतसंवृतयोः उच्चारणभेदो वा कल्प्यः इत्यलं बहुना इति। इतः अग्रे अस्माभिः पठनीयम् अस्ति। किं कथयति अग्रे? अथ बाह्यप्रयत्नान् प्रपञ्चयति। प्रपञ्चयति इत्यपि नामधातुरेव वर्तते। प्रपञ्च इति शब्दात् सिद्धः भवति। प्रपञ्च इति शब्दात् अपि सिद्धः भवति। तत्र पचि इति धातुः अस्माभिः पूर्वं चर्चितः अपि वर्तते। तस्य ण्यन्तः प्रयोगः अपि भवितुम् अर्हति। विशेषस्तु अस्माभिः अग्रे पठिष्यते। तर्हि प्रपञ्चयति नाम व्याख्याति, प्रतिपादयति इति अर्थः। किं कथयति? स्थूलाक्षरैः व्याख्याता बाह्यप्रयत्नस्त्विति। अर्थात् मूले द्रष्टव्यं, मूले किमुक्तं तत् पश्यन्तु। किमुक्तं? बाह्यप्रयत्नास्त्वेकादशधा इति। नाम बाह्यप्रयत्नाः एकादशधा भवन्ति। नाम एकादशविधाः भवन्ति इत्यर्थः। एकादशधा इति अव्ययं पदं भवति। संख्याया विधार्थे धा इति एकं सूत्रं तद्धितेषु पठिष्यते। तेन संख्याशब्देभ्यः विधार्थे धा इति प्रत्ययः भवति। तद्धा प्रत्ययान्तं शब्दस्वरूपम् अव्ययं भवति इति वयं तत्र अव्ययप्रकरणे पठिष्यामः। शब्दाधिकारप्रकरणानन्तरम् अव्ययप्रकरणम् आगमिष्यति। संज्ञाप्रकरणानन्तरं परिभाषाप्रकरणं, तदनन्तरं सन्धिप्रकरणं, तदनन्तरं शब्दाधिकारप्रकरणं, ततः परम् अव्ययप्रकरणं, ततः परं स्त्रीप्रत्ययप्रकरणं, ततः परं कारकप्रकरणम् आगमिष्यति इति एतावान् भागः अस्माभिः अत्र पठिष्यते लघुसिद्धान्तकौमुद्याः प्रथमे पुस्तके। अस्तु, समीचीनं। तर्हि नाम एकादशधाः नाम एकादशविधाः वर्तन्ते। के? बाह्यप्रयत्नाः इति मूले उक्तम्। व्याख्याता अत्र कथयन्नस्ति किमपि। किं कथयन्नस्ति तत् पश्यामः। अस्तु, व्याख्यात्र कश्चन विचारः उच्यमानः वर्तते। आदौ वयं तत्र बाह्यप्रयत्नाः ये उक्ताः, कति च उक्ताः, तान् एकवारं पठित्वा एव आगच्छामः। पश्यन्तु उपरि। विवारः, विवारः इति प्रथमः बाह्यप्रयत्नः। संवारः द्वितीयः। श्वासः इति तृतीयः। नादः इति चतुर्थः। घोषः इति पञ्चमः। अघोषः इति षष्ठः। अल्पप्राणः इति सप्तमः। महाप्राणः इति अष्टमः। उदात्तः इति नवमः। अनुदात्तः इति दशमः। स्वरितः इति एकादशः च इति। तत्र उक्तं स्वरितश्चेति नाम स्वरितोऽपि स्वरितः अपि च स्वरितः इति एकादश बाह्यप्रयत्नाः भवन्ति इति। एते अपि वर्णानां धर्मविशेषाः एव भवन्ति। यथा वर्णानां तत्र एतेषु त्रयः तु अस्माभिः विस्तरेण सविस्तरं पठिताः। के ते? उदात्तः, अनुदात्तः, स्वरितश्च। तत्र अस्माभिः अतीव सूक्ष्मतया अतीव विस्तरेण च काचित् चर्चा कृता वर्तते। भवतु। अस्तु, तत्र व्याख्यात्रा किमुच्यते?
एतावता अस्माभिः परिगणनमात्रं कृतम्, एकादशानां बाह्यप्रयत्नानां केवलं परिगणनं कृतं। व्याख्याता तत्र किं कथयन्नस्ति तत् पश्यामः। प्रशब्दोऽत्र चिन्त्यः, बाह्यप्रयत्नः इति उक्तं खलु। बाह्यप्रयत्नः तु एकादशधा इति मूले उक्तं खलु। प्रयत्नः इति न वक्तव्यं, यत्नः इत्येव वक्तव्यं, बाह्ययत्नः इत्येव वक्तव्यम्। एषा चर्चा एतेन पूर्वमपि कृता आसीत्, भवन्तः स्मरेयुः। न स्मरन्ति तर्हि अत्र यदुक्तं तदेव पश्यन्तु। प्रशब्दो अत्र चिन्त्यः नाम बाह्ययत्नस्य कृते प्रयत्न इति व्यवहारः चिन्तनीयः। कुतः चिन्तनीयः नाम काचित् अयुक्तिः एतेन दृश्यमाना वर्तते अत्र, अतः कथयन्नस्ति। चिन्त्यः नाम बाह्यानां यत्नानां कृते प्रशब्दपूर्वकं प्रयत्न इति संज्ञादानम् अथवा प्रयत्न इति कथनं तु चिन्तनीयम् इति उच्यते। अग्रे कथयति, प्रशब्दबलेन आभ्यन्तरप्रयत्नस्यैव प्रयत्नशब्दवाच्यतायाः तुल्यास्य सूत्रे उक्तत्वात्। नाम तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रे भाष्ये, भाष्यमिति साक्षात् न उक्तवान्, परन्तु तत्रैव स्यात्, यतः तत्रत्यमेव प्रामाण्यं तत्र अङ्गीकार्यं भवति। नाम प्रशब्दबलेन, नाम प्रशब्दः यदा योज्यते तदा तद्बलेन न प्रशब्दस्य प्रयोगेण आभ्यन्तरप्रयत्नस्य एव प्रशब्दवाच्यतायाः, नाम तत्र प्रशब्दः यदि शब्दात् पूर्वं योजितः तर्हि आभ्यन्तरप्रयत्नः एव तत्र अवगन्तव्यः, आभ्यन्तरप्रयत्नः एव तत्र ज्ञातव्यः इति। तस्य एव प्रशब्दवाच्यतायाः नाम आभ्यन्तरयत्नस्यैव, नाम प्रशब्दबलेन आभ्यन्तरयत्नस्यैव, नाम आभ्यन्तरयत्नः यः वर्तते सः तस्य आभ्यन्तरयत्नस्य एव प्रयत्नशब्दवाच्यतायाः, नाम प्रयत्नशब्दः नाम प्रयत्नशब्देन वाच्यता तस्य गम्यते, कस्य आभ्यन्तरप्रयत्नस्य अथवा आभ्यन्तरयत्नविशेषस्य इति। नाम प्रयत्नशब्दः वाचकः भवति, कस्य वाचकः भवति, आभ्यन्तरयत्नस्य वाचकः केवलः प्रयत्नशब्दः भवति इति तुल्यास्य सूत्रे उक्तत्वात्। नाम तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र, तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र तथा उक्तं वर्तते इत्यर्थः। एवं किल। ततः कथयति, यत्नो अग्रे पुनः कारणं कथयति, यत्नो द्विधा इत्युपक्रमाच्च, नाम उपक्रमः नाम आरम्भः, नाम स्वयमेव पूर्वमुक्तं यत्नः द्विधा वर्तते इति। तर्हि तत्र द्विधा यः यत्नः वर्तते तत्र प्र इति योज्यते चेत् तर्हि तस्मात् आभ्यन्तरप्रयत्नः एव ग्राह्यः, बाह्ययत्नाय प्रयत्न इति व्यवहारः न कर्तव्यः। तद् भाष्यविरुद्धम् अपि वर्तते, किञ्च तत्र स्वयमेव तत्र एवमपि आरम्भः कृतः वर्तते, यत्नो द्विधा इति। तर्हि द्विधा यदा भेदः कृतः तर्हि प्र इति शब्दयोजनेन तत्र आभ्यन्तरस्यैव आभ्यन्तरस्यैव यत्नस्य ग्रहणं कर्तव्यं। बाह्यः यत्नः यः वर्तते तस्य कृते तु प्र इति तत्र न योजनीयं। प्र इति यदि बाह्यस्य कृते अपि योजितः शब्दः तर्हि आभ्यन्तरे बाह्ये च तत्र भेदविशेषः न स्यात् इति। नाम्ना तु भेदः अवगम्येत, परन्तु तेषां वाच्यशब्दे भेदः न स्यात्, वाचकशब्दे भेदः न स्यात्। वाचकशब्दस्तु प्रयत्नः यत्नश्च इति एव। अत्र विशेषः नास्ति। अस्यां पङ्क्तौ भवतां तथा नाम अस्याः पङ्क्तेः विषयः ग्राह्यः एव इति नास्ति। यदि अभिप्रायः अस्याः पङ्क्तेः नापि अवगम्यते त्यक्तुं शक्यते। एतावानेव आक्षेपः बाह्यस्य कृते प्रयत्नः न वक्तव्यः इति एषः व्याख्याता कथयति, चिन्त्यः सः व्यवहारः इति कथयति। तेन विशिष्टः अपायः यः कोऽपि नास्ति। अस्तु, तर्हि तत्र युक्तिं दर्शयति एषः व्याख्याता, काञ्चन युक्तिं दर्शयति। का युक्तिः नाम अत्र प्रशब्दपूर्वकः यत्न इति शब्दः
अथवा प्र इति प्रादिपूर्वकः यत्निति शब्दः बाह्ययत्नाय अपि व्यवह्रियमाणः यदि अस्ति तर्हि तत्र एवं वा सङ्गतिः कर्तव्या। कथं सङ्गतिः कर्तव्या तत्र कथयति। अविवक्षितार्थः वा अत्र प्रशब्दः, नाम अत्र प्रशब्दः यः वर्तते सः अविवक्षितार्थः वर्तते। तस्य कश्चन विशिष्टः अर्थः अत्र न विवक्षितः वर्तते। नाम तत्र अपि च विशिष्टः यथा वयं प्रादिनाम् उपसर्गाणां योजनेन तत्र अर्थान्तरस्य लाभं कुर्मः, तादृशम् अर्थान्तरम् अत्र न विवक्षितं वर्तते। अथवा अस्य नाम यः कोऽपि अर्थः एतेन अत्र न विवक्षितः वर्तते। केवल तत्र शब्दालङ्करणाय शब्दसौन्दर्याय एव अस्य प्रयोगः कृतः वर्तते इति एषः मार्गान्तरम् अत्र कथयन् अस्ति। नाम अस्माभिः भाष्यस्य एव वचनम् अङ्गीकर्तव्यं। बाह्ययत्नाय यत्न इत्येव व्यवहारः कर्तव्यः। प्र इति यत्र योजितः तत्र उपसर्गः, तत्र प्रयत्न इत्येव व्यवहारः कर्तव्यः इति व्याख्यातुः कश्चन आग्रहः वर्तते। तावदेव अत्र विशेषः, तावानेव विशेषः अस्ति, नान्यत्। समीचीनम्। अग्रे कथयति। अग्रे किं कथयति तत् पश्यन्तु। उदात्तानुदात्तस्वरितशब्दाः धर्मपराः इति भवन्तः स्मरेयुः। तत्र समाहारस्वरितः, तत्र अस्माभिः पठितम् उदात्तत्वानुदात्तत्वे वर्णधर्मौ इति। नाम वर्णे विद्यमानः कश्चन धर्मविशेषः एषः। कः? उदात्तः। अपि च कः? अनुदात्तः। अपि च कः? तयोः समाहारः स्वरितः। नाम वर्णे विद्यमानः कश्चन धर्मविशेषः, नाम वर्णे विद्यमानः कश्चन प्रकारविशेषः इति। यश्च अस्माभिः विविधैः वैदिकैः उदाहरणैः तत्र पूर्वं पठितम् एव वर्तते। समाहारस्वरितः इति सूत्रव्याख्यावसरे। समीचीनम्। अग्रे कथयति। कस्य को बाह्ययत्नः इत्याकाङ्क्षायां तद्व्यवस्थां श्लोकद्वयेन सङ्गृह्णाति। इदानीम् एकादश बाह्य यत्नाः वा अथवा दीक्षितव्यवहारानुसारेण बाह्यप्रयत्नाः वा एकादश अस्माभिः पठिताः खलु। तर्हि ते एकादश बाह्यप्रयत्नाः ये वर्तन्ते, ते बाह्यप्रयत्नाः कस्य वर्णस्य तेषु कः बाह्यप्रयत्नः भवति इति खलु जिज्ञासा जायते। तस्याः जिज्ञासायाः अपेक्षितम् उपशमनम्। तद् नाम तस्य सरलरीत्या श्लोकद्वयेन तत्र सङ्ग्रहं करोति। तदेव कथयति। कस्य को बाह्ययत्नः इत्याकाङ्क्षायां तद्व्यवस्थां, नाम अस्य वर्णस्य अयं बाह्यप्रयत्नः इति एतादृशीं व्यवस्थां द्वयेन श्लोकद्वयेन सङ्गृह्णाति। अतः श्लोकः पठनीयः। कथयति व्याख्याता खयामिति, अर्थात् मूले श्लोकद्वयं पठनीयम्। इदं श्लोकद्वयं दीक्षितस्य एव रचना भवति। अहं सकृत् अनयोः श्लोकयोः पाठं करोमि। खयां यमाः खयः कः पौ। भवन्तः मम उच्चारणम् अवधानेन शृण्वन्तु। शक्यं यदि तस्य मनसि अनुकरणम् अपि कुर्वन्तु। यदि क्वचित् दोषः मम उच्चारणे भासेत तर्हि निश्चयेन मां पश्चात् भवन्तः सूचयन्तु। अहं तत्र नूनमेव परिष्कारं करिष्यामि। अस्तु। खयां यमाः खयः कः पौ विसर्गश्शर एव च एते श्वासानुप्रदाना अघोषाश्च विवृण्वते कण्ठमन्ये तु घोषाः स्युः संवृता नादभागिनः अयुग्मा वर्गयमगा ञणश्चाल्पासवस्मृताः।
इति अस्ति कारिकाद्वयं यस्य कारिकाद्वयस्य सरलम् अतीव सरलम् अस्ति इदं कारिकाद्वयम्। इदं कारिकाद्वयं यदि अस्माकं कण्ठे अस्ति तर्हि वयं विनाश्रमं कण्ठे अपि अस्ति अपि च अवगमनपथे अपि अस्ति यदि, तर्हि वयं विनाश्रमं विना क्लेशं तत्र झटित्येव अस्य वर्णस्य एते बाह्यप्रयत्नाः वर्तन्ते, अस्य वर्णस्य एते बाह्यप्रयत्नाः वर्तन्ते इति वयं सर्वस्यापि वर्णस्य विषये झटित्येव वक्तुं शक्नुमः। समीचीनम्। अस्तु, वार्तिकद्वयं पठितम्। इदानीं वार्तिकद्वये दृष्टिं स्थापयन्तः वयम् अग्रिमं व्याख्यानं पश्यामः। व्याख्याता किं कथयति? कथयति खयामिति अग्रे कथयति यमशब्दो व्याख्यास्यते। खयां तु परिचयः अस्माकम् अस्ति एव। वयं खय इति प्रत्याहारस्य रूपसिद्धिं कृत्वा आगताः स्मः। समीचीनम्। अतः यमशब्दः व्याख्यास्यते इत्युच्यते एतेन। यमशब्दस्य व्याख्यानं वयं करिष्यामः। अग्रे कथयति वयं न करिष्यामः, परन्तु तत्र ग्रन्थकारेण एव करिष्यते। नाम यमः नाम कः? यमः अत्र नाम खयां यमाः इत्युक्तं खलु। खयां तत्र यमः, तत्र यं प्रत्याहारः नास्ति। तथा चेत् यम् इत्यस्य मकारान्तस्य प्रथमाविभक्तेः बहुवचनान्तता स्यात्। तत्र क्व खयां यमः, यं यमौ यमः एवं रीत्या स्यात्। परन्तु तथा नास्ति। तत्र यम इति अकारान्तः एव शब्दः वर्तते। तस्य अकारान्तस्य शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं वर्तते। क्व वार्तिके पश्यन्तु, खयां यमाः। खयः च के भवन्ति इति अस्माभिः प्रत्याहारनिर्माणद्वारा ज्ञातं वर्तते। खपछटथ चटतव इत्यादि सूत्रस्य खकारादारभ्य तत्र कपै इत्यस्य सूत्रस्य य इति इतवर्णसंज्ञकं वर्णं यावत् खय इति प्रत्याहारः भवति। तत्र संज्ञकानां वर्णानां परिगणनं विहाय ये वर्णाः अवशिष्यन्ते ते वर्णाः खै वर्णाः भवन्ति इति वयं जानीमः। समीचीनं। यमशब्दस्तु व्याख्यास्यते। नाम यमशब्दस्य तु मूले एव अग्रे व्याख्या करिष्यते इति। अग्रे कथयति श्वासः अनुदानं। तत्र पश्यन्तु, कारिकामपि पश्यन्तु। खयां यमाः खयः कः पौ। नाम खयां यमाः, खयः च, खयप्रत्याहारे वर्तन्ते ये वर्णाः ते अः कः पौ इत्यनेन क्रमशः जिह्वामूलीयम् उपद्मानीयं च गृह्यते। तस्मिन् विषये अग्रे वक्ष्यते। अपि च विसर्गः अपि च शरः एते प्रथमपङ्क्तौ ये परिगणिताः। अधुना सामान्येन वार्तिकस्य सामान्येन अन्वयम् अपि च सामान्येन अर्थं कथयन्नस्ति व्याख्याता। अग्रे मूले स्वयमेव ग्रन्थकारः अस्याः तत्र कारिकायाः अथवा एतत् कारिकाद्वयस्य अथवा एतत् श्लोकद्वयस्य स्वयमेव अग्रे व्याख्याता व्याख्यानं करिष्यति। समीचीनम्। तर्हि किं कथयति? कस्य को बाह्य अस्तु तज्जातं। प्रथमा पङ्क्तिः जाता। खयां यमाः खयः कपौ विसर्गः शर एव च। अधुना वयं सामान्येन अर्थं पश्यन्तः स्मः इत्यपि मया उक्तमेव। अग्रे व्याख्याता किं कथयन्नस्ति तत् पश्यन्तु। श्वासः अनुप्रदानं येषां ते श्वासानुप्रदानाः। तत्र वार्तिके उक्तं खलु, श्लोके उक्तं खलु, एते श्वासानुप्रदानाः। एते के? ये एते प्रथमपङ्क्तौ परिगणिताः अथवा प्रथमपादद्वये ये परिगणिताः ते एते नाम श्वासानुप्रदानाः भवन्ति। तर्हि श्वासानुप्रदानः नाम कोऽर्थः? श्वासानुप्रदानाः इत्यस्य अर्थः अवगन्तव्यश्चेत् तर्हि तत्र पश्यन्तु, पठन्तु। श्वासः अनुदानं येषां ते श्वासानुप्रदानाः इत्युच्यते। अनुप्रदानं
इत्यस्य अर्थः भवति बाह्ययत्नः इत्येव, अथवा बाह्यप्रयत्नः इत्येव अर्थः अनुप्रदानम् इत्यस्य भवति। तर्हि श्वासानुप्रदानाः इत्यत्र बहुव्रीहि समासः भवति। कथं? श्वासः अनुप्रदानं येषां ते श्वासानुप्रदानाः इतोपि स्पष्टीकुर्वन् अग्रे कथयति, श्वासाख्यबाह्ययत्नवन्तः इत्यर्थः। नाम एतेषां बाह्ययत्नः यः भवति तस्य नाम भवति श्वासः। केषां? ये प्रथमपङ्क्तौ परिगणिताः, एते अर्थात् एते ये प्रथमपङ्क्तौ परिगणिताः, एते श्वासानुप्रदानाः भवन्ति। नाम श्वासः एतेषां बाह्ययत्नः भवति। अपि च तत्रैव श्लोकस्य पङ्क्तौ पश्यन्तु, अग्रे लिखितम् अघोषाश्च विवृण्वते। नाम एते अघोषाः अपि भवन्ति। विवृण्वते, तत्र विवृण्वते कण्ठम् एतावत्पर्यन्तम् अन्वयः भवति सकृदेव। पश्यन्तु, अतः एव व्याख्याता किं कथयति, अग्रे आगत्य पश्यन्तु। विवृण्वते कण्ठम् अर्थात् कण्ठस्य तत्र विवृतिः जायते, कण्ठस्य विस्तारः जायते, विस्तारः जायते, नाम विवृतिः जायते। अतः एतेषां विवारः इत्यपि बाह्यप्रयत्नः भवति इत्यर्थः। तद् कथयति अग्रे, विवारः येषां यत्नः इति भावः इति। अतः पश्यन्तु पुनः मूले द्वितीयां पङ्क्तिं पश्यन्तु श्लोकस्य, एते श्वासानुप्रदानाः अघोषाश्च विवृण्वते कण्ठम् एतावत्पर्यन्तम् अन्वयः भवति। नाम अग्रे द्वितीयश्लोकस्य प्रथमपादे विद्यमानस्य कण्ठम् इत्यस्य सम्बन्धः तत्र द्वितीयया पङ्क्त्या सह भवति। तत्रापि विवृण्वते इत्यनेन क्रियापदेन सह भवति। अर्थात् एते के? प्रथमपङ्क्तौ ये पठिताः ते एते अर्थात् श्वासानुप्रदानः, अर्थात् श्वास इति बाह्यप्रयत्नः तेषां भवति। अग्रे उक्तम् अघोषाश्च, नाम अघोषः इति बाह्यप्रयत्नः भवति। अग्रे उक्तं विवृण्वते कण्ठम्, एवं खलु? नाम एतेषां विवारः इति बाह्यप्रयत्नः अन्यः अपि एकः भवति। केषां? ये प्रथमश्लोकस्य प्रथमपादद्वये ये पठिताः खयां यमाः इत्यादयः। समीचीनं। विस्तरेण तु स्वयमेव अग्रे व्याख्यानं करिष्यति सूक्ष्मतया मूले एव इति उक्तमेव अस्ति भवतां कृते। अग्रे कथयति, अतः वयं सामान्येन अधुना एतत् श्लोकद्वयस्य अर्थचिन्तनं स्मः कुर्वन्तः। अग्रे किं कथयति तत् पश्यन्तु। संवृताः संवाराख्ययत्नवन्तः। क्व संवृताः इति आगतं पश्यन्तु। अन्ये तु घोषाः स्युः। द्वितीयं श्लोकं पश्यन्तु, द्वितीयस्य श्लोकस्य प्रथमपादादारभ्य पश्यन्तु। तत्र कण्ठम् इत्यस्य तु सम्बन्धः गतश्लोके उक्तेन विवृण्वते इति क्रियापदेन सह वर्तते इति कथितम् एव। अन्ये तु घोषाः स्युः, नाम अन्ये ये वर्तन्ते, नाम ये अवशिष्टाः, ये अन्ये परिशिष्टाः वर्तन्ते। के? ये प्रथमपङ्क्तौ परिगणिताः, खयां यमाः, खयः कफ्पौ विसर्गशर एव च इति एतेषाम् अपेक्षया ये अन्ये परिशिष्टाः अवशिष्टाः वा ते इति। अस्तु, तर्हि किं व्याख्याता किं कथयति? संवृताः अर्थात् संवाराख्ययत्नवन्तः, नाम तृतीयायां पङ्क्तौ येषां कृते संवृताः इति उच्यमानं वर्तते अन्येषां कृते। अन्ये ते के? तदपि अग्रे स्पष्टः भविष्यति विषयः। ते संवृताः नाम ते श्लोकानुसारं यदि पश्यामः तर्हि तेषां बाह्यप्रयत्नः घोषः भवति, संवृतः भवति, अपि च नादभागिनः, अपि च संवृतः नाम संवारः इति यदस्माभिः उपरि 11सु पठितः अन्यतमः। संवारः वस्तुतः तदेव। यद्यपि संवृत इति आभ्यन्तरप्रयत्नमपि अस्माभिः पूर्वं पठितं, परन्तु तस्य एव नामान्तरं संवारः इति अस्ति इत्येव भवन्तः चिन्तयन्तु। तर्हि उभयोः मध्ये कः भेदः अस्ति इति चेत् तत्र सूक्ष्मः कश्चन भेदः वर्तते इति अस्माभिः पूर्वं तत्र किञ्चन विवरणं व्याख्याने पठितम् आसीत्। आभ्यन्तरप्रयत्नः नाम कः? वर्णानां, यः वर्णानाम् उत्पत्तेः प्रागेव
अन्तः अस्माभिः चेष्ट्यते, नाम यस्य चेष्टा इव किञ्चित् भवति। बाह्यप्रयत्नः कः? यः वर्णानाम् उत्पत्तेः समनन्तरमेव तत्र येषां प्रवृत्तिः भवति, ते बाह्यप्रयत्नाः भवन्ति इति एतादृशः कश्चन विशिष्टः तत्र विशिष्टः सूक्ष्मश्च भेदः अत्र वर्तते संवृतसंवारयोः मध्ये। समीचीनम्। तर्हि अत्र संवार इत्यस्य कृते संवृत् इत्येव तत्र व्यवहारः कृतः वर्तते कारिकायां। किम् उक्त्वा? कण्ठम् अन्ये तु घोषाः स्युः संवृता नादभागिनः इत्युक्तम्। अग्रे कथयति नादभागिनः अर्थात् नादाख्ययत्नभाजः, एवं खलु? नाम अन्ये ये अवशिष्टाः वर्णाः तेषां बाह्यप्रयत्नः नादः इत्यपि भवति इत्यर्थः। एवं किल? अस्तु, अग्रे किमुक्तं? श्लोकस्य चतुर्थीं पङ्क्तिं पश्यन्तु, अथवा द्वितीयश्लोकस्य तृतीयं पादं पश्यन्तु। अयुग्माः वर्गयमगा यणश्चाल्पासवस्मृताः इति एतत् पश्यन्तु। तर्हि तत्र अयुग्मा वर्गयमगा इत्युच्यते किल? तस्य सामान्येन अर्थं कथयन् अस्ति। पश्यन्तु, अयुग्मा वर्गयमगा कथयति अग्रे। कादिपञ्चकं चादिपञ्चकं टादिपञ्चकं तादिपञ्चकं पादिपञ्चकम् इति पञ्चवर्गाः वर्तन्ते। नाम कादिपञ्चकं नाम क ख ग घ ङ, चादिपञ्चकं नाम च छ ज झ ञ, टादिपञ्चकं नाम ट ठ ड ढ ण, तादिपञ्चकं नाम त थ द ध न, एवं खलु? इति पादिपञ्चकं नाम प फ ब भ म इति पञ्चवर्गाः वर्तन्ते, प्रसिद्धाः, लोकप्रसिद्धाः इति वयं जानीमः, संस्कृतलोकप्रसिद्धाः। तत्र अयुग्मा वर्गयमगा इत्यस्य सामान्येन अर्थं कथयन् अस्ति। किं कथयति? वर्गगताः यमगताश्च अयुग्माः। तत्र अयुग्माः के भवन्ति? अयुग्माः नाम न युग्माः, अयुग्माः, एवं किल? अथवा न वर्तते युग्मं येषां ते अयुग्माः इति। अतः अविद्यमानं युग्मं येषां ते अयुग्माः, अर्थात् 1 3 5 7 9 11 13 इति एतादृश्याः संख्याः तत्र अयुग्मत्वं भजन्ते, अथवा इति एतादृशसङ्ख्यावच्छिन्नाः पदार्थाः अथवा सङ्ख्येयपदार्थाः, नाम येषां परिगणनाय आसां सङ्ख्यानाम् उपयोगः स्वीक्रियते, ते तादृश्यः ताः सङ्ख्याः अथवा ते पदार्थाः अपि अयुग्माः इत्युच्यन्ते। एवमेव युग्माः इत्यस्य यदि व्याख्यानं कुर्मः तर्हि 2 4 6 8 10 12 एतादृशाः वर्णाः ये भवन्ति ते वर्णाः तत्र अयुग्माः भवन्ति इत्यर्थः। समीचीनम्। अतः किं कथयति? वर्गगताः यमगताः इति अर्थः कुतः आगतः इति चेत् वर्गयमगाः इति श्लोके उक्तं खलु, अयुग्माः वर्गयमगाः। वर्गश्च यमश्च, वर्गयमौ वर्गयमौ गताः, वर्गयमगताः, अतः वर्गयमयोः गताः ये ते वर्गयमगताः, ते वर्गयमगाः इति गम् धातोः डप् प्रत्यये सति वर्गयमगाः इत्यस्य प्रयोगस्य तत्र सिद्धिः जायते। अतः वर्गयमगाः इत्यस्मादेव अयमर्थः आयाति, नाम वर्गगताः यमगताश्च के अयुग्माः ये सन्ति। अयुग्माः वर्गयमगाः इत्युक्तं खलु, तर्हि तदेव वर्गगताः नाम वर्गे भवन्ति ये ते, यमगताः नाम यमे च भवन्ति ये के अयुग्मवर्णाः। अयुग्मवर्णाः के? प्रथम, अग्रे कथयन्नस्ति तद् प्रथम तृतीय पञ्चमवर्णाः इत्यर्थः, नाम एते ये अयुग्मवर्णाः भवन्ति। समीचीनम्। ते तर्हि अग्रे किमपि अयुग्मा वर्गयमगाः यणश्चाल्पासवस्मृताः, तस्य अर्थं कथयति। बाह्यप्रयत्नप्रपञ्चस्तु गतपङ्क्तौ एव समाप्तः,
येन अग्रे कश्चन अन्यः विषयः उच्यमानः वर्तते एतेषाम् अयुग्मानां युग्मानाञ्च विषये उक्त्वा किमपि अन्यदत्र वक्तुम् इष्यते। किम् इष्यते तदेव कारिकां पश्यन्तु। अयुग्माः वर्गयमगाः यणः च अल्पासवः स्मृताः इति। तत्र नाम प्रथमतृतीयपञ्चमाः इत्यर्थः। ततः यणः यणप्रत्याहारे ये भवन्ति वर्णाः अन्तर्भूताः तेऽपि अत्र परिगणिताः। अल्पासवः स्मृताः। अल्पासवः नाम अल्पः वर्तते असुः येषां ते अल्पासवाः। अल्पासवः नाम अल्पप्राणाः इत्यर्थः। नाम तर्हि यण अपि या तत्र यण् इत्यस्मिन् हयवर ल एतेषामपि तत्र अल्पप्राणत्वमेव भवति इति। इदानीम् अन्तिमायां पङ्क्तौ केषां वर्णानाम् अल्पप्राणत्वं भवति केषाञ्च महाप्राणत्वं भवति इति तत्र कथितं वर्तते। ये अन्तिमायां पङ्क्तौ परिगणिताः के अयुग्माः वर्गयमगाः यणश्च अल्पासवः इति ये परिगणिताः शब्दाः तान् शब्दान् विहाय ये शब्दाः अवशिष्टाः वर्तन्ते समीचीनं। नाम युग्माः यथा कवर्गे ख घ एतद्वर्णद्वयमपि युग्मं वर्तते। कुतः? द्वितीयचतुर्थस्थाने वर्तते। एवं प्रथमं तृतीयं पञ्चमं च यत् स्थानं भवति तत् स्थानं तत्र अल्पप्राणत्वं भजते इत्यर्थः। समीचीनं। तदेव उक्तं खलु अल्पासवाः अल्पप्राणाः इति। एतावत्पर्यन्तं व्याख्यात्रा कारिकायाः यानि पदानि सन्ति तेषां पदानां क्व क्व कथं कथं केन केन च सह अन्वयः वर्तते इति सामान्येन अस्माकं कृते बोधितं। विस्तरेण तु व्याख्या इदानीम् एतत् पद्यद्वयस्यापि प्रथमस्य पद्यस्यापि द्वितीयस्य चापि पद्यस्य विस्तरेण व्याख्या तु व्याख्यात्रा स्वयमेव करिष्यते इत्यर्थः। समीचीनं। तदर्थम् अग्रे किं कथयन्नस्ति अधुना व्याख्याता तदस्ति द्रष्टव्यं। किं कथयति चेत् तत्र उच्यते श्लोकद्वयं व्याख्यास्यन् इति। व्याख्यास्यन् इति तत्र शत्रन्तप्रयोगः वर्तते। लृट् लकारार्थद्योतकः नाम लृट् लकारे लृट् लकारस्य नाम भविष्यतः तत्र अर्थः ज्ञापितः भवति। व्याख्यान् इत्यपि प्रयोगः साधुः, व्याख्यासन् इत्यपि प्रयोगः साधुः। व्याख्यान् इति केवल शत्रन्तप्रयोगः वर्तते। व्याख्यास्यन् इति तु भविष्यत् नाम भविष्यति अर्थे विद्यमानं शत्रन्तपदं भवति। अस्तु, तर्हि किं कथयति पुनः तत्रैव गच्छामः। नाम अथ श्लोकद्वयं नाम बाह्यप्रयत्नानां परिचयाय यत् श्लोकद्वयं पूर्वमुक्तं तद् श्लोकद्वयं व्याख्यास्यन् नाम द्वयोः श्लोकयोः व्याख्यानं कुर्वन् यमशब्दं तावत् सामान्यतः व्याचष्टे। नाम यमशब्दस्य एव आदौ अर्थं कथयन् अस्ति। नाम को नाम यमः इति सामान्यतया आदौ उच्यमानं वर्तते। केन उच्यमानं वर्तते इति चेत् उपरि पङ्क्तिः वर्तते। का पङ्क्तिः वर्तते? वर्गेष्वित्यादिना इति अस्ति। तर्हि पश्यन्तु, वर्गेषु इत्यत्र का विभक्तिः श्रूयते चेत् षष्ठी विभक्तिः श्रूयते न वा? तर्हि इतः अग्रे मया उक्तमेव, इतः अग्रे कारिकाद्वयस्य अपि व्याख्या स्वयं ग्रन्थकारेण उच्यमाना अस्ति इति। तर्हि श्लोकद्वयं व्याख्यासन् यमशब्दं तावत् सामान्यतः व्याचष्टे। नाम यमशब्दस्य अर्थः कः? यम इति अकारान्तः यः पुल्लिङ्गशब्दः वर्तते तस्य अर्थः कः इति ज्ञातव्यम्।
सामान्यतः व्याचष्टे व्याचष्टे इत्यस्य कः अर्थः व्याख्याति वि अपि च वि इति अपि च आङ् इति उपसर्गद्वयपूर्वकत्वात् चक्षिणः इति नैव चक्षिन् व्यक्तायां वाचि इत्यनेन तत्र इत्यस्मात् धातोः तत्र अथवा इत्यस्य धातोः तत्र लट् लकारे प्रथमपुरुषे एकवचने अयं प्रयोगः भवति व्याचष्टे। उपसर्गद्वयस्य योजनेन अस्य रूपस्य निर्माणं जातं वर्तते। यद्यपि वयं जानीमः तत्र चक्षिन् इति केवलस्य शुद्धस्य धातोः यदि अस्माभिः उपयोगः क्रियते तर्हि तु चष्टे इत्येव क्रियापदं भवति। चष्टे इत्यस्य अर्थः कः वदति इत्यर्थः। कुतः? यतः अत्र यः धातुः वर्तते तस्य चक्षिन् व्यक्तायां वाचि इति अर्थः भवति। यथा भाष ब्रू वद एतेषां यः अर्थः भवति स एव अर्थः व्याचष्टे इत्यस्य भवति। एवमेव ग्रन्थकारो नाम टीकाग्रन्थकारः अथवा व्याख्याता तत्र पदे पदे अग्रे बहुत्र व्याचष्टे इत्यस्य प्रयोगस्य शब्दस्य करिष्यति। तत्र च सर्वत्र अस्माभिः अयमेकः एव अर्थः बुद्धौ स्थापनीयः, नाम व्याचष्टे अर्थात् व्याख्याति, व्याख्यानं करोति इत्यर्थः। समीचीनं। तर्हि तत्र क्रमेण गच्छति। किं कथयति? वर्गेष्वित्यादिना मूले उपरि पश्यन्तु, पङ्क्तिं समग्रां पठित्वा आगच्छामः एकवारं। वर्गेषु आद्यानां चतुर्णां पञ्चमे परे मध्ये यमो नाम पूर्वसदृशो वर्णः प्रातिशाख्ये प्रसिद्धः इत्युच्यते। एवं किल? तस्य व्याख्यानम् अस्ति क्रियमाणम् इति। किं कथयति व्याख्याता? अग्रे पश्यन्तु। एकवारम् अहं सरलार्थम् अस्याः पङ्क्तेः कथयामि। वर्गेषु आद्यानां चतुर्णां पञ्चमे परे, नाम वर्गाः भवन्ति खलु, कुचुटु तुपु एते पञ्चवर्गाः सन्ति। तस्मिन् सर्वस्मिन् अपि वर्गे आद्याः ये तावत् सन्ति चत्वारः वर्णाः, यथा क ख ग घ च छ ज झ ट ठ ड ढ। तेषु चतुर्षु एवं खलु एकैकस्मात् अपि वर्णात् यदा पञ्चमः कश्चन परतः भवति, नाम कस्यापि वर्गस्य पञ्चमः वर्णः यदा परतः भवति तदा मध्ये यः वर्णः लब्धः भवति सः वर्णः अपि कीदृशः? पूर्वसदृशः यः भवति तस्य नाम भवति यमः। सः यम इति नाम्ना व्यवह्रियते इति प्रातिशाख्यग्रन्थेषु, वैदिकव्याकरणाय प्रसिद्धाः सन्ति ये प्रातिशाख्यग्रन्थाः, तेषु प्रातिशाख्यग्रन्थेषु इति असौ विषयः अस्ति प्रसिद्धः इत्यर्थः। समीचीनम्। अस्तु, तर्हि तत्र अग्रे किं कथयति पश्यामः। इति सामान्येन मया अर्थः उक्तः वर्तते। अधुना विशेषेण अर्थः तु अत्र अग्रे वक्ष्यते। समीचीनम्। वर्गेष्वित्यादिना, तदनन्तरम् आद्यानां चतुर्णाम् इति निर्धारणे षष्ठी। अत्र इदानीं कश्चन विचारः अस्ति, अवधानेन शृण्वन्तु। आद्यानां चतुर्णाम् इत्यत्र या षष्ठी प्रयुक्ता वर्तते तस्याः षष्ठ्याः कश्चन विशिष्टः अर्थः अस्ति भोः। एषा षष्ठी निर्धारणषष्ठी वर्तते। केन सूत्रेण इति चेत् एकं सूत्रं यतश्च निर्धारणम् इत्याख्यं किञ्चन सूत्रम् अस्माभिः तत्र कारकप्रकरणे पठिष्यते अथवा विभक्त्यर्थप्रकरणे पठिष्यते। तेन निर्धारणे षष्ठी अपि भवति, सप्तमी अपि भवति। यतश्च निर्धारणं, तत्र च इत्यनेन सप्तम्याः अपि तत्र षष्ठी सप्तमी इति उभयोः अपि तत्र विधानं भवति। यथा पुरुषाणां रामश्रेष्ठः इति वदामः, तर्हि तस्य अर्थः कः? नाम
तत्र वयं बहुषु पुरुषेषु एकस्य पुरुषस्य रामस्य निर्धारणं कुर्मः। ततः तस्य निर्धारणार्थं तत्र येभ्यः निर्धारणं क्रियते तेभ्यः षष्ठीविभक्तिः उच्यते। अतः पुरुषाणाम् इति कथयामः। पक्षे सप्तमी अपि भवति। अतः पुरुषेषु रामः श्रेष्ठः इत्युच्यते। केन सूत्रेण सा षष्ठी विधीयते निर्धारणषष्ठी इति चेत् यतश्च निर्धारणम् इति किञ्चन सूत्रं तेन विधीयते। तत्र कथयति नाम इदानीं प्रकृतमनुसरामः। आद्यानां चतुर्णाम् इत्यत्र निर्धारणषष्ठी वर्तते। नाम आद्याः ये सन्ति चत्वारः तेभ्यः तत्र निर्धारणं करिष्यते। अथवा तेषु आद्येषु चतुर्षु कस्यचित् निर्धारणविषयः अत्र गम्यमानः वर्तते। निर्धारणं तु कस्य तद् अग्रे ज्ञास्यते। परन्तु सद्यः अत्र व्याख्यात्रा कः विचारः आरब्धः वर्तते तम् एकवारं शृण्वन्तु। यावत् शक्यम् अवगन्तुं प्रयत्नं कुर्वन्तु। विस्तरस्तु अग्रे पठिष्यते। तत्र अग्रे कथयन्नस्ति एकैकस्मात् इति अध्याहार्यम्। खलु नाम एकैकस्मात् इत्यस्य अध्याहारः कर्तव्यः। कुतः कर्तव्यः? तस्य अध्याहारस्य का अपेक्षा इति चेत् नाम अस्य वाक्यस्य यद्वाक्यम् उपरि उच्यमानं वर्तते किं वर्गेषु आद्यानां पञ्चमे परे, एतस्य वाक्यस्य स्पष्टतया अर्थज्ञानाय तत्र पश्यन्तु किमुक्तवान्, एकैकस्मात् इत्यस्य अध्याहारः तत्र कर्तव्यः इति। तर्हि तत्र उच्यते एकैकस्मात् इति अध्याहारं कृत्वा वाक्यं वक्तव्यं। तदा वाक्यं कथं भविष्यति पश्यन्तु, वदामि। नाम क्व अध्याहारः कर्तव्यः इति अध्याहारं कृत्वा वाक्यं वदामि। मूलवाक्यं पश्यन्तु। वर्गेषु आद्यानां चतुर्णाम् एकैकस्मात् पञ्चमे परे। निर्धारणषष्ठी अस्ति, पक्षे सप्तमी अपि भवितुम् अर्हति। अतः कथं तत्र पठनीयं? नाम एवमपि पठितुं शक्नुमः। सप्तम्यन्ततया अपि पाठः अस्माभिः कर्तुं शक्यते स्वस्य अवगमनाय। इति चेत् वर्गेषु अग्रे आद्येषु चतुर्षु, वस्तुतः तत्र का विभक्ति वर्तते? षष्ठी। सा षष्ठी निर्धारणषष्ठी। निर्धारणषष्ठ्यां निर्धारणे सप्तमी अपि भवति। अतः सरलार्थम् अस्माभिः एवमपि वक्तुं शक्यते, सारल्यार्थं किम्, आद्येषु चतुर्षु तदनन्तरं यस्य अध्याहारः कर्तव्यः तत्तत्र योजनीयं। कस्य अध्याहारः कर्तव्यः इति चेत् किम् उक्तवान्? एकैकस्मात्। तर्हि वाक्यं कथं वक्तव्यं? वर्गेषु आद्येषु चतुर्षु एकैकस्मात् पञ्चमे परे मध्ये यमो नाम पूर्वसदृशो वर्णः प्रातिशाख्यप्रसिद्धः। एवं रीत्या तत्र कारिका पठनीया। एवं रीत्या इयं पङ्क्तिः पठनीया। एषा च पङ्क्तिः नाम अस्याः पङ्क्तेः आरभ्य पूर्वं खयां यमाः खयः कः इति तत्र यद् श्लोकद्वयं यत् पठितं वर्तते तस्य व्याख्यानस्य आरम्भः भवति। तस्य व्याख्यानं यदि अस्माभिः कर्तव्यं तर्हि तत्र एकैकस्य अपि शब्दस्य अर्थः खलु ज्ञातव्यः। तर्हि तत्र यमः नाम कः इति खलु स्पष्टता अस्माकं भवेत्। इति चेत् सः यमः कः भवति इति आदौ अत्र सूक्ष्मतया ग्रन्थकारेण बोध्यमानं वर्तते। अत्र दीक्षितमतानुसारं यमः नाम कः, नाम प्रातिशाख्ये एवं यमः उक्तः वर्तते इति यदुक्तं वर्तते तत् सम्यक्तया भवन्तः जानन्तु। पश्चात् प्रातिशाख्यग्रन्थं दृष्ट्वा तत्र किम् एवमेव यमानां स्वरूपम् उक्तं वर्तते वा अथवा किञ्चित् तत्र स्वरूपं भिद्यते वा इति विषयः अपि पश्चात् भवतां कृते विशिष्य तत्र वैदिकीं व्यवस्थां ज्ञातुम् इच्छन्ति ये तेभ्यस्तु निश्चयेन एषा व्यवस्था उपयोगाय भवत्येव। अस्तु, तर्हि आम् किमुच्यते? नाम एकैकस्मात् इत्यस्य अध्याहारः कर्तव्यः, तदा अर्थः स्फुटः भवति।
अस्तु, अस्मिन् विषये अस्माभिः इतोपि ज्ञातव्यं वर्तते, परन्तु कश्चन विचारः इतोपि अत्र क्रियमाणः वर्तते व्याख्यात्र, तत् शृण्वन्तु। वयं यमानां तत्र ज्ञानं कुर्वन्तः स्मः इत्यपि बुद्धौ स्थापनीयम्। यमाः किमर्थम् अपेक्षिताः? बाह्यप्रयत्नाः केषां केषां वर्णानां के भवन्ति इति परिज्ञानाय। समीचीनं। कथयति एकैकस्मात् इति अध्याहार्यं तेन व्याख्यां पश्यन्तु। तेन अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजाहि युक्ते इति परशब्दयोगे पंचमी प्रसंगात् आद्यानां चतुर्णाम् इति षष्ठी अनुपपन्ना इति निरस्तं। बोधयामि पंक्तिं। तत्र परशब्दयोगे पंचमी विभक्तिः भवति। केन सूत्रेण भवति? एकं सूत्रं वर्तते, विभक्त्यर्थप्रकरणे एव अस्माभिः तत् सूत्रं पठिष्यते। विभक्त्यर्थप्रकरणं नाम कारकप्रकरणं। तत्र अस्माभिः इदं सूत्रं पठिष्यते। तत्र उच्यते, तत्र सूत्रं वर्तते, अन्यारादितरर्थे दिक्छब्दाञ्चूत्रपदाजाहि युक्ते। तेन सूत्रेण परशब्दयोगे पंचमी विभक्तिः भवति। तथा चेत् यदा वयं पङ्क्तिं पश्यामः, दीक्षितेन लिखितां पङ्क्तिं पश्यामः, का पङ्क्तिः अस्ति? वर्गेषु आद्यानां चतुर्णां पंचमे परे इति। तत्र परशब्दयोगे कथं षष्ठी उपयुज्यते? परे इत्यस्य विशेषणं वर्तते पंचमे इति। पंचमे परे नैव, पंचमे इत्यस्य विशेषणं वर्तते परे इति। तर्हि परे इत्यस्य परशब्दस्य योगे तु पंचमी खलु भवति। अतः कथं तत्र आद्यानां चतुर्णाम् इत्यत्र षष्ठी उच्यमाना वर्तते? तत्रापि निर्धारणषष्ठी एषा इत्युच्यमानं वर्तते। असङ्गतिः खलु। परशब्दयोगे कदापि षष्ठी वा सप्तमी वा न भवति। तस्मात् परः, तस्मात् परे इत्येव प्रयोगः भवति। नाम पंचमी एव तत्र व्यवह्रियते। अनुशासनम् अपि वर्तते, साक्षात् सूत्रमेव वर्तते, अन्यारादितरर्थे दिक्छब्दान् इत्यादि। एवं खलु। तर्हि षष्ठी अत्र न युज्येत। समीचीनं। नाम षष्ठी अत्र असङ्गता, नाम षष्ठी अत्र अनुपपन्ना वर्तते, अयुक्ता वर्तते, असिद्धा वर्तते। असिद्धं नाम पूर्वोत्तरासिद्धम् इति असिद्धत्वं न, नाम अयुक्तता अत्र षष्ठ्याः वर्तते। अनुपपन्न इति शब्दस्य अर्थाः मया उक्ताः एते। पङ्क्तौ उक्तः वर्तते खलु, अनुपपन्ना इति पदम् उक्तं वर्तते खलु, तस्य विषये कथयन्नस्मि। पुनः पश्यन्तु पङ्क्तिम्। अन्यारादितरर्थे इति परशब्दयोगे पंचमी प्रसङ्गात्, नाम पंचम्या खलु भाव्यम्। आद्यानां चतुर्णाम् इति षष्ठी अनुपपन्ना इति ये वदन्ति, इति ये जनाः वदन्ति, नाम परशब्दयोगे पंचमी एव भवति, षष्ठी अत्र न युज्यते इति तेषाम् इदं मतं निरस्तं। कथं निरस्तं? पङ्क्तेः आरम्भे पश्यन्तु किमुक्तं? तेन निरस्तं। तेन केन निरस्तम् इति चेत् ततः अपि पूर्वं गच्छन्तु। एकैकस्मात् इति यद् अध्याहृतम् इति यः अध्याहारः कृतः, तेन अध्याहारेण सर्वापि मर्यादा सम्पन्ना। तर्हि वाक्यं कथं भविष्यति? मया उक्तमेव। उपरि पश्यन्तु। वर्गेषु आद्यानां चतुर्णाम् एकैकस्मात् पंचमे परे। तदा परशब्दस्य योगे एकैकस्मात् इति पंचमी विभक्तिः तत्र उपस्थिता भविष्यति। यच्च पंचम्यन्तं पदम् अस्माभिः तत्र अध्याहारबलात् तत्र आनीतं वर्तते। एवञ्च अध्याहारेण अत्र पंचम्याः सङ्गतिः अपि च षष्ठ्याः स्वकीये स्थाने निर्धारणत्वेन सङ्गतिः अस्माभिः ज्ञातव्या इत्यर्थः। समीचीनम्।
इति कश्चन विचारः अत्र उक्तः। भवन्तः विभक्त्यर्थप्रकरणे यदा अन्यारादितदर्थे इति सूत्रं विस्तरेण पठिष्यन्ति, यतश्च निर्धारणम् इति चापि सूत्रं विस्तरेण पठिष्यन्ति, तदा इतोपि कदाचित् भवताम् एषः विषयः स्फुटः स्यात् इति अहं भावयामि। भवतु नापि अयं विषयः स्फुटः स्यात्, तर्हि किं कथयितुम् इच्छति अत्र पङ्क्त्या तत् सामान्येनपि भवन्तः अवगन्तुं शक्नुवन्ति, क्लेशो नास्ति। किं कथयति व्याख्याता अग्रे पश्यन्तु। यमो नामेति इत्युक्तं खलु, मूले उक्तम् अस्ति इदं पश्यन्तु। यमो नाम पूर्वसदृशो वर्णः प्रातिशाख्ये प्रसिद्धः। अग्रे कथयति, व्याख्यातुः अनुसारमेव गच्छामः। व्याख्यातुः अनुसारमेव पङ्क्तेः नाम यमबोधनपरायाः पङ्क्तेः अर्थं वयं कुर्मः। अस्तु, यमबोधनपरस्याः पङ्क्तेः अर्थं वयं ज्ञास्यामः। अस्तु, नामशब्दः इति पर्यायः। नाम पङ्क्तौ नाम इत्यनेन कः अर्थः अवगन्तव्यः इति। नाम इति शब्दः कस्यचित् संज्ञार्थं तु उपयुज्यते, सत्यम् अङ्गीकुर्मः। इति इत्यस्मिन् अर्थे अपि उपयुज्यते, अर्थात् मध्ये यमः इति पूर्वसदृशः वर्णः, एवं रीत्या तत्र भवद्भिः अर्थः अवगन्तव्यः इत्यर्थः। तदयम् अर्थः नाम पङ्क्तेः अर्थः एवं भवद्भिः अवगन्तव्यः। सरलीकृत्य अग्रे कथयन् अस्ति इदानीं। कादि चादि टादि तादि पादि पञ्चकात्मकेषु, कादि चादि टादि तादि पादि पञ्च जातः खलु एते, पादि पञ्चकात्मकेषु वर्गेषु एतद् पञ्चकम् एकं वर्तते, वर्गाणाम् एकं पञ्चकं वर्तते। तत्र कादिः एकः वर्गः वर्तते, चादिः अपरः वर्गः वर्तते, टादिः अपरः वर्गः वर्तते, तादिः अपरः वर्गः वर्तते, पादिश्च अन्यः कश्चन अपरः वर्गः वर्तते। कथयति, एषु वर्गेषु के वर्णाः अन्तर्भवन्ति तानपि वयं जानीमः। कादिः कखगघङ, चादिः छछजझञ, टादिः टठडढण, तादिः तथदधन, पादिः पफबभम। अतः एषु वर्गेषु एकैकस्य वर्गस्य नाम एकः अपि यः वर्गः वर्तते तस्य, अर्थात् अथवा प्रत्येकं यः वर्गः वर्तते तस्य वर्गस्य एकैकस्य वर्गस्य आद्यानां चतुर्णां मध्ये तत्र आद्याः ये चत्वारः सन्ति, यथा उदाहरणाय कादिः क ख ग घ, चादिः च छ ज झ, टादिः ट ठ ड ढ, तादिः त थ द ध, पादिः प फ ब भ। एतेषां नाम वर्गाणाम् आद्यानां चतुर्णां मध्ये एकैकस्मात् नाम एतेषां चतुर्णां मध्ये यङ्कमपि वर्णं भवन्तः स्वीकुर्वन्तु, तस्मात् एकैकस्मात् पञ्चमे वर्णे परे नाम एतेषु वर्गेषु आद्याः ये चत्वारः वर्णाः वर्तन्ते तेभ्यः कश्चन एकः वर्णः यदि स्वीकृतः अथवा एकैकः वर्णः यदि स्वीक्रियते क्वचित्, तस्मात् कस्यचित् वर्गस्य पञ्चमः वर्णः यदि परतः भवति, पञ्चमे वर्गे परे मध्ये नाम कस्मिन् मध्ये नाम एषः यः कस्य मध्ये नाम अथवा कयोः मध्ये नाम एषः यः वर्गेषु तत्र आद्यानां चतुर्णां मध्ये कश्चन एकः वर्णः यः भवद्भिः गृहीतः वर्तते, ततः तस्य अपि च पञ्चमः वर्णः कस्यचित् वर्गस्य अग्रे वर्तते, तस्य च मध्ये वर्णो तस्य च मध्ये किं कथयति अग्रे, पूर्ववर्णसदृशः वर्णः नाम पूर्ववर्णसदृशः यः वर्णः भवति सः यमः भवति इति प्रातिशाख्ये प्रसिद्धम् अस्ति। नाम प्रातिशाख्ये एवं रीत्या चर्चितं वर्तते, तत्र एवं रीत्या निदर्शनं दत्तं वर्तते अथवा निर्वचनं यमस्य कृतं वर्तते इत्यर्थः। एवं किल इति पङ्क्तिः पठिता। इदानीम् अस्याः पङ्क्तेः उदाहरणेषु विनियोगः कर्तव्यः वर्तते। यदि एतावत्पर्यन्तम् अपि पङ्क्तौ
कश्चन सन्देहः अवशिष्टः स्यात् भवतां तर्हि अचिरेण एव अस्याः पङ्क्तेः समन्वयनं तत्र उदाहरणे कृत्वा यद् दर्शयिष्यति कः ग्रन्थकारः तानि उदाहरणानि दृष्ट्वा एषा पङ्क्तिः भवतां पूर्णतया स्पष्टतां यास्यति। तानि च उदाहरणानि वयम् अग्रिमे पाठे पठिष्यामः। अतः अद्य तावद् वयम् एतावन्तम् एव विषयम् अत्र चर्चितवन्तः अथवा अपि च अत्रैव वयम् अस्य पाठस्य उपसंहरणं कुर्मः। अत्रैव मङ्गलं क्रियते। एवञ्च पञ्चविंशः पाठः एषः संज्ञाप्रकरणस्य समाप्तिं गच्छति। इतः परं षड्विंशस्य पाठस्य आरम्भो भविष्यति। तं पाठं वयम् अग्रिमे सत्रे पठिष्यामः। अस्तु। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।